द्वात्रिंशः सर्गः। ततः शाखान्तरे लीनं दृष्ट्वा चलितमानसा वेष्टितार्जुनवस्त्रन्तं विद्युत्सङ्घातपिङ्गळम् सा ददर्श कपिं तत्र प्रश्रितं प्रियवादिनं फुल्लाशोकोत्कराभासं तप्तचामीकरे क्षणम् मैथिली चिन्तयामास विस्मयं परमं गता अहो भीममिदं रूपं वानरस्य दुरासदं दुर्निरीक्ष्यमिति ज्ञात्वा पुनरेव मुमोहसा विललापभृशं सीता करुणं भयमोहिता राम रामेति दुःखार्ता लक्ष्मणीति च भामिनी रुरोद बहुधा सीता मन्दं मन्दस्वरा सती सा तं दृष्ट्वा हरिश्रेष्ठं विनीतवदुपस्थितं मैथिली चिन्तयामास स्वप्नोऽयमिति भामिनी सा वीक्षमाणा पृथुभुग्नवक्त्रं शाखामृगेन्द्रस्य यथोक्तकारं ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं बुद्धिमतां वरिष्ठम् सा तं समीक्ष्यैव भृशं विसंज्ञा गतासु कल्पेन बभूव सीता चिरेण संज्ञां प्रतिलभ्य भूयो विचिन्तयामास विशालनेत्रा स्वप्ने मयायं विकृतोऽद्य दृष्टः शाखामृगः शास्त्रगणैर्निषिद्धः स्वस्त्यस्तु रामाय स लक्ष्मणाय तथा पितुर्मे जनकस्य राज्ञः स्वप्नोऽपि नायन्न हि मेऽस्ति निद्रा शोकेन दुःखेन च पीडितायाः सुखं हि मे नास्ति यतोऽस्मि हीना तेनेन्दुपूर्णप्रतिमाननेन रामेति रामेति सदैव बुद्ध्या विचिन्त्य वाचा ब्रुवती तमेव तस्यानुरूपाञ्च कथां तदर्थमेवं प्रपश्यामि तथा शृणोमि अहं हि तस्याद्य मनोभवेन सम्पीडिता तद्गतसर्वभावा विचिन्तयन्ती सततं तमेव तथैव पश्यामि तथा शृणोमि मनोरथस्यादिति चिन्तयामि तथापि बुद्ध्या च वितर्कयामि किं कारणं तस्य हि नास्ति रूपं सुव्यक्तरूपश्च वदत्ययं माम् नमोऽस्तु वाचस्पतये सवज्रिणे स्वयंभुवे चैव हुताशनाय च अनेन चोक्तं यदिदं ममाग्रतो वनौकसा तच्च तथास्तु नान्यथा। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 32 सर्गः। 33 सर्गः। सोऽवतीर्यद्रुमात्तस्माद्विद्रुमप्रतिमाननः विनीतवेषः कृपणः प्रणिपत्योपसृत्य च तामब्रवीन्महातेजा हनुमान् मारुतात्मजः शिरस्यञ्जलिमाधाय सीतां मधुरया गिरा कानुपद्मपलाशाक्षी क्लिष्टकौशेयवासिनी द्रुमस्य शाखामालम्ब्य तिष्ठसि त्वमनिन्दिते किमर्थं तव नेत्राभ्यां वारिस्रवति शोकजं पुण्डरीकपलाशाभ्यां विप्रकीर्णमिवोदकम् सुराणामसुराणां वा
नागगन्धर्वरक्षसां यक्षाणां किन्नराणां वा का त्वं भवसि शोभने का त्वं भवसि रुद्राणां मरुतां वा वरानने वसूनां हि वरारोहे देवता प्रतिभासि मे किन्नु चन्द्रमसाहीना पतिता विबुधालयात् रोहिणी ज्योतिषां श्रेष्ठा श्रेष्ठा सर्वगुणान्विता का त्वं भवसि कल्याणी त्वमनिन्दितलोचने कोपाद्वा यदि वा मोहाद्भर्तारमसि ते क्षणे वसिष्ठं कोपयित्वा त्वं नासि कल्याण्यरुन्धते को नु पुत्रः पिता भ्राता भर्ता वा ते सुमध्यमे अस्माल्लोकादमुं लोकं गतं त्वमनुशोचसि रोदनादतिनिश्वासाद् भूमिसंस्पर्शनादपि न त्वां देवीमहं मन्ये राज्ञः संज्ञावधारणात् व्यञ्जनानि च ते यानि लक्षणानि च लक्षये महिषी भूमिपालस्य राजकन्यासि मे मता रावणेन जनस्थानात् बलादपहृता यदि सीता त्वमसि भद्रन्ते तन्ममाचक्ष्व पृच्छतः यथा हि तव वैदैन्यं रूपं चाप्यतिमानुषं तपसा चान्वितो एषस्त्वं राममहिषी ध्रुवं सा तस्य वचनं श्रुत्वा रामकीर्तनहर्षिता उवाच वाक्यं वैदेही हनुमन्तं द्रुमाश्रितं पृथिव्यां राजसिंहानां मुख्यस्य विदितात्मनः स्नुषा दशरथस्याहं शत्रुसैन्यप्रतापिनः दुहिता जनकस्याहं वैदेहस्य महात्मनः सीता च नाम नाम्नाहं भार्या रामस्य धीमतः समाद्वादश तत्राहं राघवस्य निवेशने भुञ्जानामानुषान् भोगान् सर्वकामसमृद्धिनी तत्र त्रयोदशे वर्षे राज्येनेक्ष्वाकुनन्दनम् अभिषेचयितुं राजा सोपाध्यायः प्रचक्रमे तस्मिन् सम्भ्रियमाणे तु राघवस्याभिषेचने कैकेयी नाम भर्तारं देवी वचनमब्रवीत् न पिबेयन्न खादेयं प्रत्यहं मम भोजनम् एष मे जीवितस्यान्तो रामो यद्यभिषिच्यते यत्तदुक्तं त्वया वाक्यं प्रीत्या नृपतिसत्तम तच्चेन्न वितथं कार्यं वनं गच्छतु राघवः स राजा सत्यवाग्देव्या वरदानमनुस्मरन् मुमोहवचनं श्रुत्वा कैकेय्याः क्रूरमप्रियम् ततस्तु स्थविरो राजा सत्ये धर्मे व्यवस्थितः ज्येष्ठं यशस्विनं पुत्रं रुदन् राज्यमयाचत स पितुर्वचनं श्रीमानभिषेकात् परं प्रियं मनसा पूर्वमासाद्य वाचा प्रतिगृहीतवान्
दद्यान्न प्रतिगृह्णीयान्न ब्रूयात् किञ्चिदप्रियम् अपि जीवितहेतोर्वा रामः सत्यपराक्रमः स विहायोत्तरीयाणि महार्हाणि महायशाः विसृज्य मनसा राज्यं जनन्यैमान् समादिशत् साहन्तस्याग्रतस्तूर्णं प्रस्थिता वनचारिणी न हि मेते न हीनाय वासस्वर्गेऽपि रोचते प्रागेव तु महाभागः सौमित्रिर्मित्रनन्दनः पूर्वजस्यानुयात्रार्थे द्रुमचीरैरलङ्कृतः ते वयं भर्तुरादेशं बहुमान्यदृढव्रताः प्रविष्टा स्म पुरा दृष्टं वनं गम्भीरदर्शनं वसतो दण्डकारण्ये तस्याहममितौजसः रक्षसापहृता भार्या रावणेन दुरात्मना द्वौ मासौ तेन मे कालो जीवितानुग्रहः कृतः ऊर्ध्वन्द्वाभ्यां तु मासाभ्यां ततस्त्यक्ष्यामि जीवितम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 33 सर्गः। 34 सर्गः। तस्यास्तद्वचनं श्रुत्वा हनुमान् हरियूथपः दुःखाद्दुःखाभिभूतायाः सान्त्वमुत्तरमब्रवीत् अहं रामस्य सन्देशात् देवि दूतस्तवागतः वैदेहि कुशली रामस्त्वां च कौशलमब्रवीत् यो ब्राह्ममास्त्रं वेदांश्च वेदविदां वरः सत्त्वां दाशरथी रामो देवि कौशलमब्रवीत् लक्ष्मणश्च महातेजा भर्तुस्तेऽनुचरः प्रियः कृतवान् शोकसन्तप्तः शिरसा तेऽभिवादनम् सातयोः कुशलं देवी निशम्य नरसिंहयोः प्रीतिसंहृष्टसर्वाङ्गी हनुमन्तमथाब्रवीत् कल्याणी बत गाथेयं लौकिकी प्रतिभाति मा एति जीवन्तमानन्दो नरं वर्षशतादपि तया समागते तस्मिन् प्रीतिरुत्पादिताद्भुता परस्परेण चालापं विश्वस्तौ तौ प्रचक्रतुः तस्यास्तद्वचनं श्रुत्वा हनुमान् हरियूथपः सीतायाः शोकदीनायाः समीपमुपचक्रमे यथा यथा समीपं स हनुमानुपसर्पते तथा तथा रावणं सा तं सीता परिशङ्कते अहो धिग्दुष्कृतमिदं कथितं हि यदस्य मे रूपान्तरमुपागम्य स एवायं हि रावणः तामशोकस्य शाखान् सा विमुक्त्वा शोककर्षिता तस्यामेवानवद्याङ्गी धरण्यां समुपाविशत् हनुमानपि दुःखार्तां तां दृष्ट्वा भयमोहिताम् अवन्दत महाबाहुस्ततस्तां जनकात्मजां सा चैनं भयवित्रस्ता भूयो नैवाभ्युदैक्षत तं दृष्ट्वा वन्दमानं तु सीता शशिनिभानना अब्रवीद्दीर्घमुच्छ्वस्य वानरं मधुरस्वरा मायां प्रविष्टो मायावी यदि त्वं रावणस्वयं
उत्पादयसि मे भूयः सन्तापं तन्न शोभनम् स्वं परित्यज्य रूपं यः परिव्राजकरूपधृत जनस्थाने मया दृष्टस्त्वं स एवासि रावणः उपवासकृशान्तीनां कामरूपनिशाचर सन्तापयसि मां भूयः सन्तप्तां तन्न शोभनम् अथवा नैतदेवं हि यन्मया परिशङ्कितम् मनसो हि मम प्रीतिरुत्पन्ना तव दर्शनात् यदि रामस्य दूतस्त्वमागतो भद्रमस्तु ते पृच्छामि त्वां हरिश्रेष्ठ प्रिया रामकथा हि मे गुणान् रामस्य कथय प्रियस्य मम वानर चित्तं हरसि मे सौम्य नदीकूलं यथारयः अहो स्वप्नस्य सुखता याहमेवं चिराहृता प्रेषितं नाम पश्यामि राघवेण वनौकसं स्वप्नेऽपि यद्यहं वीरं राघवं सह लक्ष्मणं पश्येयन्नावसीदेयं स्वप्नोऽपि मम मत्सरे नाहं स्वप्नमिमं मन्ये स्वप्ने दृष्ट्वा हि वानरं न शक्योऽभ्युदयः प्राप्तुं प्राप्तश्चाभ्युदयो मम किन्नु स्याच्चित्तमोहोऽयं भवेद्वातगतिस्त्वियम् उन्मादजो विकारो वा स्यादियं मृगतृष्णिका अथवा नायमुन्मादो मोहोऽप्युन्मादलक्षणः सम्बुध्ये चाहमात्मानमिमं चापि वनौकसम् इत्येवं बहुधा सीता सम्प्रधार्य बलाबलम् रक्षसां कामरूपत्वान्मेने तं राक्षसाधिपम् एतां बुद्धिं तदा कृत्वा सीता सा तनुमध्यमा न प्रतिव्याजहाराथ वानरञ्जनकात्मजा सीतायाश्चिन्तितं बुद्ध्वा हनुमान् मारुतात्मजः श्रोत्रानुकूलैर्वचनैस्तदा तं सम्प्रहर्षयत् आदित्य इव तेजस्वी लोककान्तः शशी यथा राजा सर्वस्य लोकस्य देवो वैश्रवणो यथा विक्रमेणोपपन्नश्च यथा विष्णुर्महायशाः सत्यवादी मधुरवाग्देवो वाचस्पतिर्यथा रूपवान् सुभगः श्रीमान् कन्दर्प इव मूर्तिमान् स्थानक्रोधः प्रहर्ता च श्रेष्ठो लोके महारथः बाहुच्छायामवष्टब्धो यस्य लोके महात्मनः अपकृष्याश्रमपदान् मृगरूपेण राघवम् शून्ये येनापनीतासि तस्य द्रक्ष्यसि यत्फलम् न चिराद्रावणं संख्ये यो वधिष्यति वीर्यवान् रोषप्रमुक्तैरिषुभिर्ज्वलद्भिरिव पावकैः तेनाहं प्रेषितो दूतस्त्वत्सकाशमिहागतः त्वद्वियोगेन दुःखार्तः स त्वां कौशलमब्रवीत् लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः अभिवाद्य महाबाहुः स त्वां कौशलमब्रवीत् रामस्य च सखा देवी सुग्रीवो नाम वानरः राजा वानरमुख्यानां स त्वां कौशलमब्रवीत् नित्यं स्मरति रामस्त्वां स सुग्रीवः स लक्ष्मणः दिष्ट्या जीवसि वैदेहे
राक्षसी वशमागता न चिराद्रक्ष्यसे रामं लक्ष्मणं च महाबलं मध्ये वानरकोटीनां सुग्रीवं चामितौजसम् अहं सुग्रीवसचिवो हनुमान् नाम वानरः प्रविष्टो नगरीं लङ्कां लङ्घयित्वा महोदधिं कृत्वा मूर्ध्निपदन्यासं रावणस्य दुरात्मनः त्वां द्रष्टुमुपयातोऽहं समाश्रित्य पराक्रमम् नाहमस्मि तथा देवी यथा मामवगच्छसि विशङ्कात्यज्यतामेषा श्रद्धत्स्व वदतो मम इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 34 सर्गः 35 सर्गः तान्तु रामकथां श्रुत्वा वैदेही वानरर्षभात् उवाच वचनं सान्त्वमिदं मधुरया गिरा क्व ते रामेण संसर्गः कथं जानासि लक्ष्मणं वानराणां नराणां च कथमासीत् समागमः यानि रामस्य लिङ्गानि लक्ष्मणस्य च वानर तानि भूयः समाचक्ष्व न मां शोकः समाविशेत् कीदृशं तस्य संस्थानं रूपं रामस्य कीदृशं कथमूरो कथं बाहो लक्ष्मणस्य च शंसमे एवमुक्तस्तु वैदेह्या हनुमान् मारुतात्मजः ततो रामं यथा तत्त्वमाख्यातुमुपचक्रमे जानन्ति बत दिष्ट्या मां वैदेहि परिपृच्छसि भर्तुः कमलपत्राक्षी संस्थानं लक्ष्मणस्य च यानि रामस्य चिह्नानि लक्ष्मणस्य च यानि वै लक्षितानि विशालाक्षी वदतः शृणुतानि मे रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे तेजसादित्यसङ्काशः क्षमया पृथिवी समः बृहस्पतिसमो बुद्ध्या यशसा वासवोपमः रक्षिता जीवलोकस्य स्वजनस्य च रक्षिता रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तपः रामो भामिनि लोकस्य चातुर्वर्ण्यस्य रक्षिता मर्यादानां च लोकस्य कर्ता कारयिता च सः अर्चिष्मानर्चितोत्यर्थं ब्रह्मचर्यव्रते स्थितः साधूनामुपकारज्ञः प्रचारज्ञश्च कर्मणां राजविद्या विनीतश्च ब्राह्मणानामुपासिता श्रुतवान् शीलसम्पन्नो विनीतश्च परन्तपः यजुर्वेदविनीतश्च वेदविद्भिः सुपूजितः धनुर्वेदे च वेदेषु वेदाङ्गेषु च निष्ठितः विपुलांसो महाबाहुः कम्बुग्रीवः शुभाननः गूढजत्रुः सुताम्राक्षो रामो देवि जनैः श्रुतः दुन्दुभिस्वननिर्घोषस्निग्धवर्णः प्रतापवान् समः समविभक्ताङ्गो वर्णं श्यामं समाश्रितः त्रिस्थिरस्त्रिप्लवम्बश्च त्रिसमस्त्रिषु चोन्नतः त्रिताम्रस्त्रिषु च स्निग्धो
गम्भीरस्त्रिषु नित्यशः त्रिवलीवांस्त्र्यवनतश्चतुर्व्यङ्गस्त्रिशीर्षवान् चतुष्कलश्चतुर्लेखश्चतुष्किष्कुश्चतुस्समः चतुर्दशसमद्वन्द्वश्चतुर्दंष्ट्रश्चतुर्गतिः महोष्ठहनुनासश्च पञ्चस्निग्धोष्टवंशवान् दशपद्मो दशबृहत्त्रिभिर्व्याप्तो द्विशुक्लवान् षडुन्नतो नवतनुस्त्रिभिर्व्याप्नोति राघवः सत्यधर्मपरः श्रीमान् सङ्ग्रहानुग्रहे रतः देशकालविभागज्ञः सर्वलोकप्रियं वदः भ्राता तस्य च द्वैमात्रः सौमित्रिरपराजितः अनुरागेण रूपेण गुणैश्चैव तथाविधः तावुभौ नरशार्दूलौ त्वद्दर्शनसमुत्सुकौ विचिन्वन्तौ महीं कृत्स्नामस्माभिरभिसङ्गतौ त्वामेव मार्गमाणौ तौ विचरन्तौ वसुन्धरां ददर्शतुर्मृगपतिं पूर्वजेनावरोपितम् ऋष्यमूकस्य पृष्ठे तु बहुपादपसङ्कुले भ्रातुर्भयार्तमासीनं सुग्रीवं प्रियदर्शनम् वयं तु हरिराजन्तं सुग्रीवं सत्यसङ्गरम् परिचर्यास्महे राज्यात् पूर्वजेनावरोपितम् ततस्तौ चिरवसनौ धनुः प्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यं देशमुपागतौ सतौ दृष्ट्वा नरव्याघ्रौ धन्विनौ वानरर्षभः अवप्लुतो गिरेस्तस्य शिखरं भयमोहितः ततः स शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः तयोः समीपं मामेव प्रेषयामास सत्वरम् तावहं पुरुषव्याघ्रौ सुग्रीववचनात् प्रभु रूपलक्षणसम्पन्नौ कृताञ्जलिरुपस्थितः तौ परिज्ञाततत्त्वार्थौ मया प्रीतिसमन्वितौ पृष्ठमारोप्य तन्देशं प्रापितौ पुरुषर्षभौ निवेदितौ च तत्त्वेन सुग्रीवाय महात्मने तयोरन्योन्यसल्लापाद्भृशं प्रीतिरजायत ततस्तौ प्रीतिसम्पन्नौ हरीश्वरनरेश्वरौ परस्परकृताश्वासौ कथया पूर्ववृत्तया तन्ततः सान्त्वयामास सुग्रीवं लक्ष्मणाग्रजः स्त्रीहेतोर्वालिना भ्रात्रा निरस्तमुरुतेजसा ततस्त्वन्नाशजं शोकं रामस्याक्लिष्टकर्मणः लक्ष्मणो वानरेन्द्राय सुग्रीवाय न्यवेदयत् सश्रुत्वा वानरेन्द्रस्तु लक्ष्मणेनेरितं वचः तदासीन्निष्प्रभोत्यर्थं ग्रहग्रस्त इवांशुमान् ततस्त्वद्गात्रशोभीनि रक्षसा ह्रियमाणया यान्याभरणजालानि पातितानि महीतले तानि सर्वाणि रामाय आनीय हरियूथपाः संहृष्टा दर्शयामासुर्गतिं तु न विदुस्तव तानि रामाय दत्तानि मयैवोपहृतानि च स्वनवन्त्यवकीर्णानि तस्मिन् विगतचेतसि तान्यङ्के दर्शनीयानि कृत्वा बहुविधं तव
तेन देवप्रकाशेन देवेन परिदेवितं पश्यतस्तानि रुदतस्ताम्यतश्च पुनः पुनः प्रादीपयन्ताशरथेस्तानि शोकहुताशनं शयितं च चिरन्तेन दुःखार्तेन महात्मना मयापि विविधैर्वाक्यैः कृच्छ्रादुत्थापितः पुनः तानि दृष्ट्वा महाबाहुर्दर्शयित्वा मुहुर्मुहुः राघवः सह सौमित्रिः सुग्रीवे संन्यवेदयत् स तवादर्शनादार्ये राघवः परितप्यते महता ज्वलता नित्यमग्निनेवाग्निपर्वतः त्वत्कृते तमनिद्रा च शोकश्चिन्ता च राघवं तापयन्ति महात्मानमज्ञागारमिवाग्नयः तवादर्शनशोकेन राघवः परिचाल्यते महता भूमिकम्पेन महानिव शिलोच्चयः काननानि सुरम्याणि नदीः प्रस्रवणानि च चरन्न रतिमाप्नोति त्वामपश्यन् नृपात्मजे स त्वां मनुजशार्दूलः क्षिप्रं प्राप्स्यति राघवः समित्रबान्धवं हत्वा रावणं जनकात्मजे सहितौ रामसुग्रीवावुभावकुरुतां तदा समयं वालिनं हन्तुं तव चान्वेषणं तथा ततस्ताभ्यां कुमाराभ्यां वीराभ्यां स हरीश्वरः किष्किन्धां समुपागम्य वाली युद्धे निपातितः ततो निहत्य तरसा रामो वालिनमाहवे सर्वर्क्षहरिसङ्घानां सुग्रीवमकरोत्पतिम् रामसुग्रीवयोरैक्यं देव्येवं समजायत हनूमन्तं च मां विद्धि तयोर्दूतमिहागतम् स्वराज्यं प्राप्य सुग्रीवः समानीय हरीश्वरान् त्वदर्थं प्रेषयामास दिशो दशमहाबलान् आदिष्टावानरेन्द्रेण सुग्रीवेण महौजसा अद्रिराजप्रतीकाशाः सर्वतः प्रस्थिता महीम् ततस्ते मार्गमाणा वै सुग्रीववचनातुराः चरन्ति वसुधां कृत्स्नां वयमन्ये च वानराः अङ्गदो नाम लक्ष्मीवान् वालिसूनुर्महाबलः प्रस्थितः कपिशार्दूलस्त्रिभागबलसंवृतः तेषान्नो विप्रणष्टानां विन्ध्ये पर्वतसत्तमे भृशं शोकपरीतानामहोरात्रगणागताः ते वयं कार्यनैराश्यात् कालस्यातिक्रमेण च भयाच्च कपिराजस्य प्राणास्त्यक्तुं व्यवस्थिताः विचिन्त्य वनदुर्गाणि गिरिप्रस्रवणानि च अनासाद्य पदं देव्याः प्राणास्त्यक्तुं समुद्यताः दृष्ट्वा प्रायोपविष्टांश्च सर्वान् वानरपुङ्गवान् भृशं शोकार्णवे मग्नः पर्यदेवयदङ्गदः तव नाशं च वैदेही वालिनश्च वधं तथा प्रायोपवेशमस्माकं मरणं च जटायुषः तेषान्न स्वामि सन्देशान् निराशानां मुमूर्षताम्
कार्यहेतोरिवायातः शकुनिर्वीर्यवान् महान् गृध्रराजस्य सोदर्यः सम्पातिर्नाम गृध्रराट् श्रुत्वा भ्रातृवधं कोपादिदं वचनमब्रवीत् यवीयान् केन मे भ्राता हतः क्वच निपातितः एतदाख्यातुमिच्छामि भवद्भिर्वानरोत्तमाः अङ्गदो कथयत्तस्य जनस्थाने महद्वधं रक्षसा भीमरूपेण त्वामुद्दिश्य यथा तथम् जटायुषो वधं श्रुत्वा दुःखितः सूरुणात्मजः त्वां शशंस वरारोहे वसन्तीं रावणालये तस्य तद्वचनं श्रुत्वा सम्पातेः प्रीतिवर्धनम् अङ्गदप्रमुखाः सर्वे ततः सम्प्रस्थिता वयम् विन्ध्यादुत्थाय सम्प्राप्ता सागरस्यान्तमुत्तरम् त्वद्दर्शनकृतोत्साहा हृष्टास्तुष्टाः प्लवङ्गमाः अङ्गदप्रमुखाः सर्वे वेलोपान्तमुपस्थिताः चिन्तां जग्मुः पुनर्भीतास्त्वद्दर्शनसमुत्सुकाः अथाहं हरिसैन्यस्य सागरं प्रेक्ष्य सीदतः व्यवधूय भयं तीव्रं योजनानां शतं प्लुतः लङ्का चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टस्त्वञ्च शोकपरिप्लुता एतत्ते सर्वमाख्यातं यथा वृत्तमनिन्दिते अभिभाषस्व मां देवी दूतो दाशरथेरहम् तं मां रामकृतोद्योगं त्वन्निमित्तमिहागतम् सुग्रीवसचिवं देवी बुध्यस्व पवनात्मजम् कुशली तव काकुत्स्थः सर्वशस्त्रभृतां वरः गुरोराराधने युक्तो लक्ष्मणश्च सुलक्षणः तस्य वीर्यवतो देवी भर्तुस्तव हिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनादिह मयेयमसहायेन चरता कामरूपिणा दक्षिणादिगनुक्रान्ता त्वन्मार्गविचयैषिणा दिष्ट्याहं हरिसैन्यानां त्वन्नाशमनुशोचताम् अपनेष्यामि सन्तापं तवाभिगमशंसनात् दिष्ट्या हि मम न व्यर्थं देवि सागरलङ्घनं प्राप्स्याम्यहमिदं दिष्ट्या त्वद्दर्शनकृतं यशः राघवश्च महावीर्यः क्षिप्रं त्वामभिपत्स्यते समित्रबान्धवं हत्वा रावणं राक्षसाधिपम् माल्यवान्नाम वैदेही गिरीणामुत्तमो गिरिः ततो गच्छति गोकर्णं पर्वतं केसरी हरिः स च देवर्षिभिर्दिष्टः पिता मम महाकपिः तीर्थे नदीपतेः पुण्ये शम्बसादनमुद्धरत् तस्याहं हरिणः क्षेत्रे जातो वातेन मैथिली हनुमानिति विख्यातो लोके स्वेनैव कर्मणा विश्वासार्थं तु वैदेही भर्तुरुक्ता मया गुणाः अचिराद्राघवो देवी त्वामितो नयिता नघे एवं विश्वसिता सीता
हेतुभिः शोककर्षिता उपपन्नैरभिज्ञानैर्दूतं तमवगच्छति अतुलं च गता हर्षं प्रहर्षेण च जानकी नेत्राभ्यां वक्रपक्ष्मभ्यां मुमोचानन्दजञ्जलम् चारु तद्वदनं तस्यास्ताम्रशुक्लायते क्षणम् अशोभत विशालाक्ष्या राहुमुक्त इवोडुराट् हनुमन्तं कपिं व्यक्तं मन्यते नान्यथेति सा अथोवाच हनूमांस्तामुत्तरं प्रियदर्शना एतत्ते सर्वमाख्यातं समाश्वसि हि मैथिली किं करोमि कथं वा ते रोचते प्रतियाम्यहम् हते सुरे संयतिशम्बसादने कपिप्रवीरेण महर्षिचोदनात् ततोऽस्मि वायुप्रभवो हि मैथिली प्रभावतस्तत्प्रतिमश्च वानरः इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 35 सर्गः 36 सर्गः भूय एव महातेजा हनूमान् मारुतात्मजः अब्रवीत् प्रश्रितं वाक्यं सीताप्रत्ययकारणात् वानरोऽहं महाभागे दूतो रामस्य धीमतः रामनामाङ्कितं चेदं पश्य देव्यङ्गुलीयकम् प्रत्ययार्थं तवानीतं तेन दत्तं महात्मना समाश्वसि हि भद्रन्ते क्षीणदुःखफलाह्यसि गृहीत्वा प्रेक्षमाणा सा भर्तुः करविभूषणम् भर्तारमिव सम्प्राप्ता जानकी मुदिताभवत् चारु तद्वदनं तस्यास्ताम्रशुक्लायते क्षणम् अशोभत विशालाक्ष्या राहुमुक्त इवोडुराट् ततः सा ह्रीमती बाला भर्तृसन्देशहर्षिता परितुष्टा प्रियं कृत्वा प्रशशंस महाकपिं विक्रान्तस्त्वं समर्थस्त्वं प्राज्ञस्त्वं वानरोत्तम येनेदं राक्षसपदं त्वयैकेन प्रदर्शितम् शतयोजनविस्तीर्णः सागरो मकरालयः विक्रमश्लाघनीयेन क्रमता गोष्पदीकृतः न हि त्वां प्राकृतं मन्ये वानरं वानरर्षभ यस्य ते नास्ति सन्त्रासो रावणान्नापि सम्भ्रमः अर्हसे च कपिश्रेष्ठ मया समभिभाषितुं यद्यसि प्रेषितस्तेन रामेण विदितात्मना प्रेषयिष्यति दुर्धर्षो रामो न ह्यपरीक्षितं पराक्रममविज्ञाय मत्सकाशं विशेषतः दिष्ट्या सकुशली रामो धर्मात्मा सत्यसङ्गरः लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः कुशली यदि काकुत्स्थः किन्नु सागरमेखलां महीं दहति कोपेन युगान्ताग्निरिवोत्थितः अथवा शक्तिमन्तौ तौ सुराणामपि निग्रहे ममैव तु न दुःखानामस्ति मन्ये विपर्ययः कच्चिन्न व्यथितो रामः कच्चिन्न परितप्यते
उत्तराणि च कार्याणि कुरुते पुरुषोत्तमः कच्चिन्न दीनसम्भ्रान्तः कार्येषु च न मुह्यते कच्चित् पुरुषकार्याणि कुरुते नृपतेः सुतः द्विविधं त्रिविधोपायमुपायमपि सेवते विजिगीषु सुहृत्कच्चिन्मित्रेषु च परन्तपः कच्चिन्मित्राणि लभते मित्रैश्चाप्यभिगम्यते कच्चित् कल्याणमित्रश्च मित्रैश्चापि पुरस्कृतः कच्चिदाशास्ति देवानां प्रसादं पार्थिवात्मजः कच्चित् पुरुषकारञ्च दैवञ्च प्रतिपद्यते कच्चिन्न विगतस्नेहः विवासान्मयि राघवः कच्चिन्मां व्यसनादस्मान्मोक्षयिष्यति वानर सुखानामुचितो नित्यमसुखानामनूचितः दुःखमुत्तरमासाद्य कच्चिद्रामो न सीदति कौसल्यायास्तथा कच्चित् सुमित्रायास्तथैव च अभीक्ष्णं श्रूयते कच्चित् कुशलं भरतस्य च मन्निमित्तेन मानार्हः कच्चिच्छोकेन राघवः कच्चिन्नान्यमनारामः कच्चिन्मां तारयिष्यति कच्चिदक्षौहिणीं भीमां भरतो भ्रातृवत्सलः ध्वजिनीं मन्त्रिभिर्गुप्तां प्रेषयिष्यति मत्कृते वानराधिपतिः श्रीमान् सुग्रीवः कच्चिदेष्यति मत्कृते हरिभिर्वीरैर्वृतो दन्तनखायुधैः कच्चिच्च लक्ष्मणः शूरः सुमित्रानन्दवर्धनः अस्त्रविच्छरजालेन राक्षसान् विधमिष्यति रौद्रेण कच्चिदस्त्रेण ज्वलतानि हतन्द्रणे द्रक्ष्याम्यल्पेण कालेन रावणं ससुहृज्जनम् कच्चिन्न तद्धेमसमानवर्णं तस्याननं पद्मसमानगन्धे मया विना शुष्यति शोकदीनं जलक्षये पद्ममिवातपेन धर्मापदेशात्यजतश्च राज्यं माञ्चाप्यरण्यन्नयतः पदातिं नासीद्व्यथा यस्य नभीर्न शोकः कच्चित् सधैर्यं हृदये करोति न चास्य माता न पिता च नान्यः स्नेहाद्विशिष्टोऽस्ति मया समो वा तावद्वहं दूतजिजीविषेयं यावत् प्रवृत्तिं शृणुयां प्रियस्य इतीव देवी वचनं महार्थं तं वानरेन्द्रं मधुरार्थमुक्त्वा श्रोतुं पुनस्तस्य वचोभिरामं रामार्थयुक्तं विरराम रामा सीताया वचनं श्रुत्वा मारुतिर्भीमविक्रमः शिरस्यञ्जलिमाधाय वाक्यमुत्तरमब्रवीत् न त्वामिह स्थां जानीते रामः कमललोचने तेन त्वान्नानयत्याशु शचीमिव पुरन्दरः श्रुत्वैव तु वचो मह्यं क्षिप्रमेष्यति राघवः चमूं प्रकर्षन् महतीं हरिऋक्षगणसङ्कुलाम् विष्टम्भयित्वा बाणौघैरक्षोभ्यं वरुणालयं करिष्यति पुरीं लङ्कां काकुत्स्थः शान्तराक्षसाम्
तत्र यद्यन्तरामृत्युर्यदि देवाः सहासुराः स्थास्यन्ति पथि रामस्य सतानपि वधिष्यति तवादर्शनजेनार्ये शोकेन स परिप्लुतः न शर्म लभते रामः सिंहार्दित इव द्विपः मलयेन च विन्ध्येन मेरुणा मन्दरेण च दुर्धरेण च ते देवी शपे मूलफलेन च यथा सुनयनं वल्गो बिम्बोष्ठं चारुकुण्डलं मुखं द्रक्ष्यसि रामस्य पूर्णचन्द्रमिवोदितं क्षिप्रं द्रक्ष्यसि वैदेही रामं प्रस्रवणे गिरौ शतक्रतुमिवासीनं नागराजस्य मूर्धनि न मांसन् राघवो भुङ्क्ते न चापि मधुसेवते वन्यं सुविहितं नित्यं भक्तमश्नाति पञ्चमम् नैव दंशान्न मशकान्न कीटान्न सरीसृपान् राघवोपनयेद्गात्रात् त्वद्गतेनान्तरात्मना नित्यं ध्यानपरो रामो नित्यं शोकपरायणः नान्यच्चिन्तयते किञ्चित् स तु कामवशं गतः अनिद्रः सततं रामः सुप्तोऽपि च नरोत्तमः सीतेति मधुरां वाणीं व्याहरन् प्रतिबुध्यते दृष्ट्वा फलं वा पुष्पं वा यद्वान्यत्सु मनोहरं बहुशोहा प्रियेत्येवं श्वसंस्त्वामभिभाषते स देवि नित्यं परितप्यमानस्त्वामेव सीतेत्यभिभाषमाणः धृतव्रतो राजसुतो महात्मा तवैव लाभाय कृतप्रयत्नः सा रामसङ्कीर्तनवीतशोका रामस्य शोकेन समानशोका शरन्मुखे साम्बुदशेषचन्द्रा निषेव वैदेहसुता बभूव इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 38 सर्गः।